श्रीगुरुभ्यो नमः। हरिः ओम्। सतश्च योनिमसतश्च विवः पिता विराजा वृषभोरगीनाम् अन्तरिक्षं विश्वरूप आविवेश तमर्गैरभ्यर्चन्ति वत्सम् ब्रह्मसन्दं ब्रह्मणा वर्धयन्तः ब्रह्मदेवान् जनयत् ब्रह्म विश्वमिदं जगत् ब्रह्मणः क्षत्रं निर्मितं ब्रह्म ब्राह्मण आत्मना अन्तरस्मिन्निमे लोकाः अन्तर्विश्वमिदं जगत् ब्रह्मैव भूतानां ज्येष्ठम् तेन कार्हति स्पर्धितुम् ब्रह्मन् देवास्त्रयस्त्रिगुंशत् ब्रह्मन्निन्द्र प्रजापति ब्रह्मणः विश्वा भूतानि नावीवान्तः समाहिता चतस्र आशाः प्रचरन्त्वग्नयः इमन्नो यज्ञन्नयतो प्रजानन् घृतं बिन्वन्नचरगुं सुवीरम् ब्रह्म समिद्भवत्याहुतीनाम् आगावो अग्मन्नुत भद्रमक्रन् सीदन्तु गोष्ठे रणयन्वस्मे प्रजापतिः पुररोपा इह स्युः इन्द्राय पूर्वीर्षसो दुहानाः इन्द्राय ध्वने वृणते च शिक्षति उपेद्ददाति न स्वं मुषायति भूयो भूयो रयिमिदस्य वर्धयन् अभिन्ने खिल्ये निदधाति देवयुम् न दानशन्ति न तार्वा गावो भगो गाव इन्द्रो मे अच्छात् गावः सोमस्य प्रथमस्य भक्षः इमाया गावः सजना स इन्द्रः इच्छामि धृता मनसा चिदिन्द्रम् योऽयं गावो मेद यथा कृशञ्चित् अश्लीलं चिक्रणुथा सुप्रतीकम् भद्रं ग्रहं कृणुथ भद्रवाचः बृहद्गो वयमुच्यते सभासो प्रजापति सूर्यमसगो रिषन्तीः शुद्धा अवः पिबन्तीः मावस्तेन ईशतमाघशकुंसः परिवोहेति रुद्रस्य वृन्द